नारायणं वन्दे कृष्णं वन्दे ब्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रभासुतं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं ॐ नमो भगवते वासुदेवाय श्रीमद्भागवत महापुराण की जय वृंदावन बिहारी लाल की जय रेणा देवी माता की जय श्रीमद्भागवत महापुराण प्रथम स्कंद अथ सप्तमोध्याय शौनकोवाच निर्गते नारदे सुत भगवान बालरायण सुतवांस्तभी प्रेत तत किम करोत् विभो सुत उवाच ब्रह्मनद्यां सरस्वत्यामाश्रम पश्चिमे तटे सम्य प्रासीति प्रोक्त ऋषीणां छत्रवर्धन तस्मिन् स्वाश्रमे व्यासो बदरी षण्मण्डिते आसीनोप उपस्पृशत् पणिदध्यौ मनः स्वयं भक्तियोगेन मनसि सम्यक् प्रणिहिते मले अपश्यत् पुरुषं पूर्वं मायां च तदपाश्रयां या सम्मोहितो जीव आत्मानं त्रिगुणात्मक परोपि मनुतेनर्थं तत्कृतं चाविपद्यते अनर्थोपशमं साक्षात् भक्तियोगमधोक्षजे लोकस्य जानतो विद्वांसक्रे सात्वत संहितां यस्यां वै श्रूयमाणायां कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापहा ससंहितां भगवतीं ससंहितां भागवतीं कृत्वानुक्रमे चात्मजं सुखमध्यापयामास निवृत्तिनिरतं मुनिः शौनको उवाच सवै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहति मेतामात्मा राम समवेशत सूत उवाच आत्मा रामश्च मुनयो निर्ग्रन्था उप्यो अप्युक्रमे गुर्वन्ति हैतु किं भक्ति मिथं भूत गुण हरिः हरेर्गुणा क्षिप्तमतिर्भगवान् बालरायणी अध्य गान महदख्यानां नित्यं विष्णुजनप्रियः परीक्षितोऽथ राजस्य जन्म कर्म विलापनं संस्थान च पाण्डुपुत्राणां वक्षे कृष्ण कथोदयं यदा मृधे कौरव सृञ्जयानां वीरेशोऽथो वीरगतिं गतेषु विकोदरा विद्ध गदाभिमर्ष भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तु प्रियं द्रोणीरिति स्म पश्यन् कृष्णसुतानां स्वपतां श्रीरांसि उपाहरद विप्रियमेव तस्य जुगोषितं कर्म विगर्हयन्ति माता शिशूनां निधनं सुतानां निशम्य घोरं परितप्यमाना तदारुदत् बाष्पकलाकुलाक्षितां सान्त्वयन्तानाः तां सान्त्वयन्नाः किरीटमाली तदा शुचस्ते प्रमृजामि भद्रे यद्ब्रह्मबन्धो शिरातायिन गाण्डीव मुक्तैर्विशिखैरुपाहरे त्वाक्रम्य यस्नाश्यसिद्धग्धपुत्रा इति प्रियां बल्गु विचित्रजल्पैः ससान्त्वयि त्वा च्युतमित्रसुतः अन्वाद्रवदंसित उग्रधन्वा कपिध्वजो गुरुपुत्रं रथेन तमापतन्तं सविलक्ष्य दूरात् कुमार होद्विघ्नमना रथेन पराद्रवद् प्राणपरिशुरुभ्यां यावद्गमं रुद्रभयाद्यथार्कः यदा शरणमात्मा मोक्षत श्रान्तवाजिनं अस्त्रं ब्रह्मशिरो मेने आत्मत्राणं द्विजात्मजः अथोपस्पृश्य सलिलं सन्दधे तत्समाहितः अजानन्नुपसंहारं प्राणकृच्छ्र उपस्थिते ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाच अर्जुनोवाच कृष्ण कृष्ण महाबाहो भक्तानां भयंकर त्वमेको दहमानानामपवर्गोऽसि संसृतेः त्वामाद्यः पुरुषः साक्षाद्दीश्वरः प्रकृतेः परः मायां विदस्य चिच्छक्त्या कैवल्ये स्थित आत्मनि स एव जीवलोकस्य मायामोहितचेतसः विदत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणं तथायं चावतारस्ते भुवो भारजीर्षया स्वानां चानन्यभावानां मनुध्यानाय चासकृत किमिदं स्वीकृतो वेति देवदेव न वेदम्यहं सर्वतो मुखमायाति तेज परमदारुणं श्रीभगवान्वाच व्यतेदं द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितं नैवासौ वेदसंहारं प्राणबाध उपस्थिते नह्यस्यान्यतमं किञ्चिदस्त्रं प्रत्यवकर्षणम् अजह्यस्त्र तेज उन्नदमस्त्र गुह्यस्त्र तेजसा सूत उवाच सुता भगवता प्रोक्तं फाल्गुनः परवीरः स्पृष्ट्वा वा पृष्ट्वा पस्तं परिक्रम्य ब्राह्मं ब्राह्माय सन्दधे समत्यान्योन्यमुभयोस्तेजसी सरसंवृते आवृत्य रोदशीखं च वृद्धातेर्कवन्निवत् दृष्ट्वास्त्र तेजस्तु तयो स्त्रीलोकान् प्रदहन महत् दह्यमानः प्रजाः सर्वाः साम्भर्तकमं सत् प्रजोपप्लवमालक्ष्य लोकव्यतिकरं च तं मतं च वासुदेवस्य संजहारार्जुनो द्वयं तत् आसाद्यता तरसा दारुणं गौतमी सुतं बबन्धामर्षतां राक्षः पशुं रसनया यथा शिबिराय निनिसन्तं दाम्ना बद्वारि पुम्बलात् प्राहार्जुनं प्रकुपितो भगवान् अम्बुजे क्षण मौन मैनं पाथारशित्रातुं ब्रह्मबन्धुमिमं जहि यो सावनागसः सुप्ता नवधिन् निशि बालकान् मतं प्रमत्तमुन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरतं भीतं नरिपुं हन्ति धर्मविद स्वप्राणान् यः परः प्राणैः मनुष्याणा
प्रपोषणाद्य घृणः खलः तद्वदस्तस्य हि श्रेयो यद्दोषाद्यात्यधः पुमान् प्रतिश्रुतं च भवता पाञ्चाल्ये शृणुतो मम अहरिषे शिरस्तस्य यस्ते मानिनि पुत्राः तदसौ बधतां पाप आततायात्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलपांसनः एवं परीक्षता धर्मं पार्थः कृष्णेन चोदितः न इच्छद्धन्तुं गुरुसुतं यद्यप्यात्महनं महान् अथोपेत स्वशिबिरं गोविन्दप्रियसारथी निवेदयतं प्रियायै शोचन्त्यात्मजान् हतान् तथा हृतं पशुवत् पाशबद्ध ममाङ्मुखं कर्मजुगुप्सितेन निरीक्ष कृष्णापकृतं गुरोः सुतं वामस्वभावा कृपया ननाम च उवाच चाशहन्त्यास्य बन्धनानयनं सती मुचतां मुचतामेष ब्राह्मणो नितरां गुरोः शरहस्यो धनुर्वेदः सविसर्गोप संयम अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात् मनोरथं पत्न्यास्ते नान्वगाद्वीरसूः कृपी तद्धर्मज्ञ महाभाग भवद्भिर्गौरवं कुलं विजनं नार्हति प्राप्तुं पूज्यं वन्द्यमभीष्णशः मारोदि दश जननी गौतमी पतिदेवता यथा मृतवत्साता रोदिम्यश्रुमुखी मुहो यहि कोपितं ब्रह्मकुलं राजन्ये रजितात्मभिः कुलं प्रहदहत्याशु सान्वन्दं सुचार्पितं सुत उवाच धर्मं न्यायं सकरुणं निर्विलीकं समं महत् राजा धर्मसुतो राज्ञः प्रत्यनन्दद्वचो द्विजः नकुलः सहदेव स युधानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्येयाश्च योषितः तत्राहमसितो भीमस्तस्य श्रेयान् वद स्मितः न भर्तुर्नातुनश्चाथे योहन् सुप्तान् शिशून् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युरिदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्नहन्तव्य आततायि बधार्हणः मयि भो भयमानातं परिपाह्यनुशासनम् कुरु प्रतिश्रुतं सत्यं यत्तत् सान्त्वयता प्रियां प्रियं च भीमसेनस्य पाञ्चाल्या मह्यमेव च श्रुतो वाच अर्जुनः सहसा ज्ञाय हरेर्हार्दमथासिना मणिं जहारमो धन्यं द्विजस्य सह मोर्धजं विमोच्य रश्नना बद्धं बालहत्या हत प्रभं तेजसा मणिना हीनं शिबिरान् निरपयापयत् वपनं द्रविणादानं स्थानान् निर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्यस्ति दैहिकः पुत्रशोकातुराः सर्वे पाण्डवाः कृष्णया स्वानामृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् इति श्रीमद्वादिमहाप्राणिपारंशं संहितां प्रथमस्कन्धे द्रौणिनिग्रहो नाम सप्तमोऽध्यायः श्रीहरये नमः भक्तिसुतौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति अथ अष्टमोऽध्यायः श्रुतौ वाच अथ देशं परेतानां स्वानामुदकमिच्छतां दातुं स कृष्णा गङ्गायां पुरस्कृत्य एव श्रियः तेन नियोदकं सर्वे विलप्य च वृषं पुनः आप्लुता हरिपादाब्जरजःपूतशरीजले तत्रासीत् कुरुपतिं धृतराष्ट्रं सहानुजं गान्धारीं पुत्रशोकार्तां पितां कृष्णां च माधवः सान्त्वयामास मुनिविरहत बन्धून् सुचार्पितान् भूतेषु कालस्य गतिं दर्शयन्न प्रतिक्रियां साधयित्वा जातशत्रुः साम्राज्यं कृतवैर्हृतं घातयित्वा सतो राज्ञः क च स्पर्शख्यतायुषः याजयित्वा स्वमेधैस्तं त्रिभिरुत्तमकल्पकैः तद्यशः पावनं दिक्षु शतमन्योरिवातनुद आमन्त्र्य पाण्डुपुत्रां स सैनेयोद्धव संयुतः द्वैपायनादिभिर्विप्रहि पूजितैः प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां रथमास्थितः उपलेभे विधावन्ति मुत्तरां भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वद्भयं पश्ये यत्र मृत्युः परस्परम् अभिद्रवति मामीश सरस्तप्ता यशो विभो कां दहतु मां नाथ मामे गर्भो निपात्यतां श्रुतोवाच उपधार्य वचस्तस्य भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रोणेरस्त्रम् अबोध्यत तर्हे वाथ मुनिश्रेष्ठ पाण्डवः पञ्चसायकान् आत्मनो अभिमुखान् दीप्ता नालक्ष्यास्त्राणि पाददोः व्यसनं वीक्षत तेषामनन्य विषयात्मनां सुदर्शनेन वा स्वास्त्रेण स्वानां रक्षां व्यधाद विभो अन्तस्थः सर्वभूतानामात्मा योगेश्वरो हरिशो मायया वृणोद् गर्भं वैराट्याः कुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्त्वमोघं प्रजा प्रतिक्रियं वैष्णवं तेजा साध्य समसामेद्भिगुद वह संस्थाहेतदाश्चर्यं सर्वाश्चर्यमये च्युते य इदं माया देव्या सृजत्यवति हन्त्यजः ब्रह्मतेजो विनिर्मुक्तैरात्मजहि सह कृष्णया प्रयाणाभिमुखं कृष्णमिदमाः पृथा सति कुञ्चुवाच नमसे पुरुषं
त्वाद्य मीश्वरम प्रकृतिः परम अलक्ष्यम सर्वभूतानाम् अन्तर्बहिरवस्थितम् माया च वनिका छन्न मज्ञाधो क्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहं साना मुनिना ममलात्मना भक्तियोग विधानार्थं कथं पश्येमहि श्रियः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्द गोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रे यथा ऋषिकेशखलेन देवकी कंसेन रुद्धाति चिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपदगणात् विशान् महाग्नेः पुरुषाददर्शनात् सत्तदशतसभाया वनवासकृच्छतः मृधे मृधे नेकमहारथाश्रतो द्रोण्यस्त्रतस्थास्म हरे भैराक्षिताः विपदः सन्तु नः शाश्वत तत्र तत्र जगद्गुरो भवतु दर्शनं यत् स्याद् पुनर्भवदर्शनं जन्मेश्वर्यसुत श्रीभिरेधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वां किञ्चन गोचरं नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वां कालमीशान मनादिनिधनं विभुं स्मम समं चरन्तं सर्वत्र भूतानां यन्मिथः कलिः न वेद कश्चित् भगवंश्च कृषितं तवेह मानस्य नृणां विडम्बनं नयस्य कश्चित् दयितोऽस्ति कश्चित् द्वेष्यश्च यस्मिन् विषमामतिर्नृणां जन्मकर्म च विश्वात्मन्न जस्या कतुरात्मनः तिर्यङ्निर्शिषु यादशु तदत्यन्त विडम्बनं गोप्या ददे त्वयि कृता कश्चिद्धाम तावद् या ते दशासु किल लाञ्जनसम्भ्रमाक्षं वक्त्रं निनीय भव भयभावनयास्थितस्य सा मां विमोहयति भीरपि यद्विभेति केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यदोः प्रियस्वान्नोवाये मलयस्यैव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अदस्तोमस्य क्षेमाय बधाय च सुरा द्विषां भारावतारणायान्ये भूवो नाव इवो दधौ श्रीदन्त्या भूरिभारेण जातो ह्यात्मभूवार्थितः भवेस्मिन् क्लिश्यमानानामविद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्ति केचन शृण्वन्ति गायन्ति गृणन्ति अभीष्णशः स्मरन्ति नन्दन्ति तवे हितं जनाः त एव पश्यन्त्यचिरेण तावकं भवग्रवाहो भवप्रवाहो परमं पदाम्बुजम् अप्यद्यन्नस्त्वं स्वकृते हितप्रभो जिहासी सुहृदो अनुजीविनः येषां न चान्यत् भवतः पदाम्बुजात् परायणं राजसु योजितां हसां केवलं नाम रूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि ऋषिणा ऋषिकाणामिवेशितो नेयं शोभिष्यते तत्र यथेदानीं गदाधर त्वत्पदैरङ्गिता भाति स्वलक्षण विलक्षितै इमे जनपदाः सुवृद्धा सुपक्वौषधि विरुध वनाद्रिनद्युदन्वन्त्वो हे दन्ते तव वीक्षितै अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्दी दृढं पाण्डुषु वृष्णिषु त्वयि मे नन्यविषया मतिर्मधुपते सकृद् रतिमुद्वहता दद्धा गङ्गे वौघ मुदन्वति श्रीकृष्णकृष्णसख विष्णुसभावनी भावनी ध्रुव राजन्यवंश दहना नपवर्ग वीर्य गोविन्द गोद्विज सुरातिहरावतार योगेश्वर अखिल गुरो भगवन् नमस्ते सुत उवाच पृथयेतं कलपदैः परिणूताखिलोदयः मन्दं जहा सवै कुण्ठो मोहयन्निव माया ताम्बाडमित्युपामन्त्र्य प्रविश्य गजसाभयं श्रियस्य स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरीश्वरे हाज्ञैः कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासैर्नाबुध्यत सुचार्पितः आह राजा धर्म सुतश्चिन्तयन् सुरिदां वधं प्राकृतेनात्मना विप्रः स्नेहमोहवशं गतः अहो मे पश्यता ज्ञानं हृदि रूढं दुरात्मनः पारक्यस्यैव देहस्य बह्व्यो मे क्षौहिणीर्हतः बालद्विजसुरिन्मित्र पितृभ्रातृगुरुद्रुह न मे स्यान्निरयान् मोक्षो ह्यपि वर्षायुतायुतैः नैनो राज्ञः प्रजा भर्तुर्धर्मयुद्धे वधो द्विषाम् इति मे न तु बोधाय कल्पते शासनं वचः स्त्रीणां मद् स्त्रीणां मद्धतबन्धूनां द्रोहो योषा विहोथितः कर्मभिर्गृहमेधीर्नाहं कल्पो व्यपोहितुं यथा पङ्केन पङ्काम्भः सुरया वा सुराकृतं भूतहत्यां तथैव एकां न यज्ञैर्माष्टुमर्हति इति श्रीमदात्मापुराणि पारमहंस्यां संहितायां प्रथमं स्कन्धे कुन्तीस्तुतिः युधिष्ठिरानुतापो नाम अष्टमोऽध्यायः श्रीहराय नमः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः कृष्णाय वासुदेवाय हरये परमात्मने परिणतक्लेशनाशाय
गोविंदाय नमो नमः। अथ नवमोध्याय सुतोवाच इति भीतः प्रजाद्रोहात् सर्वधर्म विविदशया ततो विनशनं प्रागात यत्र देवव्रतोपतत तदा ते भ्रातरः सर्वे सदस्व हि स्वर्णभूषित हि अनुगच्छन् रथैर्विप्राव्यास धौम्यादयस्तथा भगवानपि विप्रसि रथेन सदनञ्जयः स तैर्व्यरोचत नृपः कुबेर इव गुह्यगहे दृष्ट्वा निपतितं भूमौ दिवच्युतमिवास्मरं प्रणेमुः पाण्डवा भीष्मं सानुगा स चक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च स तम राजर्षयश्च तत्र आसन् द्रष्टुं भारत भरतपुङ्गवं पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदशो भरद्वाजः शशिशोरेणुकासुतः वसिष्ठ इन्द्र प्रसद वसिष्ठ इन्द्र प्रमद स्त्रितो गृत्समदोषितः कक्षीवान् गौतमश्चित्र कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो नलमलाः शिशेरुपेता आजग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभागादुपलभ्य वसुतमः पूजयामास धर्मज्ञो देशकाल विभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात विग्रहं पाण्डुपुत्रानुपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रयरन्धीभूतेन चक्षुषा अहो कष्टमहो न्यायं यद्यूयं धर्मनन्दना जीवितुं नारथ क्लिष्टं विप्रधर्माच्युताश्रया संसिते तीरथे पाण्डवो पृथा बालप्रजावधोः युष्मत्कृते बहून् क्लेशान् प्राप्ता त्वकवती मोहो सर्वं कालकृतं मन्ये भवतां च यदा प्रियं सपालो यद्वशे लोको वायोरिवघनाबलिः यत् धर्मसुतो राजा गदा पाणिपृकोदरः कृष्णो स्त्रीगाण्डिवं चापं सुहृत्कृष्णस्ततो विपद नयस्य करिचिद् राजन् पुमान् वेदविदितं यद्वि जिज्ञासया युक्ता मोह्यन्ति कवयोऽपि तस्मादिदं दैवतन्त्रं व्यवश्य भरतर्षव तस्यानुविहितो नाथनाथ नापाहि प्रजाः प्रभो एषवे भगवान् साक्षात् दाद्यो नारायणः पुमान् मोहन् मोहयन् माया लोकं गूढशरति वृष्णेषु अस्यानुभावं भगवान् वेद गुह्यतमं शिवः देवस्य नारदः साक्षात् भगवान् कपिलो नृप यं मन्यसे मातुलेयं प्रियं मित्रं सुरितमम् अकरोः सचिवं दूतं सौरीदादथ सारथिं सर्वात्मनः समदृशो ह्यद्वयस्यानहङ्कृतेः तत्कृतं मतिवैषम्यं निरवद्यस्य न क्वचित् तथापेकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मे सुं त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन त्यजन् कलेवरं योगी मुचते कामकर्मभिः सदैव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नः सारुणलोचनो लसन् मुखाम्बुजो ध्यानपथश्चतुर्भुजः श्रुतौ वाच युधिष्ठिरस्तदा कर्ण शयानं सरपञ्जरे अपृच्छत् विविधान् धर्मान् ऋषीणां चानुशृणुतां पुरुषस्वभावविहितान् यथावर्णं यथाश्रमं वैराग्यरागोपाधिभ्यो मामनातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकामोक्षां स सहोपायान् यथा मुने नानाख्यान् इतिहासेषु वर्णयामास तत्त्वविद धर्मं प्रवदतास्तस्य सकालः प्रतिपस्थितः स यो योगिनश्छन्द मृत्योर्वाञ्छितश्च उत्तरायणः तदोपसंहृत्य गिरः सहस्रणिर्विमुक्तसङ्गं मन आदिपुरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरास्थिते मिलितदृग्व्यधारयत् विशुद्धया धारणया हता शुभस्तदीक्षयै वासुगता युधव्यधः निवृत्त सर्वेन्द्रियवृत्तिविभ्रमस्तुष्टावजन्यं विषिजनार्दनं श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवती सा तत्पुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाह त्रिभुवनकम् तमालबलं रविकर गौरवराम्बरं दधाने वपुरलककुलावृतान्नाब्जं विजयसखेरतिरस्तु मे नवद्या युधितुरगरजो विधूम्र विश्वगकचलुलितश्रमवार्यलङ्कृताशे मम निशितशरैर्विभिद्यमान त्वचि बिलसद् कवचेस्तु कृष्ण आत्मा सपदि सखि वचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवती परसैनिकायुरचना हृतवती पार्थ सखेरतिर्ममास्तु व्यवहितप्रीतना मुखं निरीक्ष्य स्वजनपदाद्विमुखस्य दोषबुद्ध्या कुमति महरदात्मविद्ययाय शरणशरति कुमति महरदात्मविद्ययाय शरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञामृतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाच लघुर्हरिरिवहन्तुमिभं गतोत्तरीयः शितभिशिखः तु विशीर्णदंशः क्षतज परिपृत आततायिनो मे प्रसभमभि ससार मद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्द विजयरथकुटुम्ब आततोत्रे धृतय
धृतहयरश्मिनी तश्रिये क्षणक्षणीये भगवतीरतिरस्तु मे मुमूर्षोर्यमिह निरीक्ष्य हतागतः स्वरूपं ललितगतिविलास बल्गुहास प्रणय निरीक्षण कल्पितोरुमानः कृतमनुकृतवत्य उन्मदान्धः प्रकृतिगमन किल यस्य गोपबद्ध्व मुनिगण निर्पवर्य सङ्कुलेन्तः सदसि युधिष्ठिर राजसूय येषाम् अर्हणमुपपेद ईक्षणीयो मम दृशिगोचर एष आविरात्मा तमि मम मजं शरीरभाजं हृदि हृदिधिष्ठितम् आत्मकल्पितानां प्रतिदृश्यमिव नैकधार्कमेकं प्रतिदृश्यमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोह सूत उवाच कृष्ण एवं भगवती मनोवाग दृष्टिवृत्ति आत्मन्यात्मा नभा आत्मन्यात्मा नमावेश्य स्वन्तः श्वास उपारमत सम्पद्यमानमाज्ञाय सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूभूस्ते तुषीं वयां शिव दिनाते तत्र दुन्दुवयो नेदुर्देवमानववादितः सशंसुः साधवो राज्ञां खात्पेतुः पुषुभृष्टयः तस्य निर्हरणादीनि सम्परे तस्य भार्गव युधिष्ठिरः कारयि मुहूर्तं दुखितो भवद तुष्टुर्मुनयो हृष्टः कृष्णं तद्गुह्यनामभि ततस्ते कृष्णहृदयः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सः कृष्णो गजाभयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभोः इति श्रीमदात्मापुराणे पारमहंस्यं संहितां पतञ्जलिः श्रीराजप्रलम्भो नाम नमोदया श्रीहरये नमः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिह्वे पिब स्वामृतमेति देव गोविन्द दामोदर माधवेति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणि गोविंद दामोदर माधवेति बोलिए श्री वृंदावन बिहारी लाल की जय रेणा देवी माता की जय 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 श्री राधे श्याम हर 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 महादेव।